ॐ नमो भगवते वासुदेवाय। ॐ सुदर्शनाय विद्महे हेतिराजाय धीमहि तन्नश्चक्रप्रचोदयात्। ॐ शङ्खं चक्रं च चापं परशुमसुमिषं शूलपाशाङ्कुशास्त्रं विभ्राणं वज्रखेटो हलमुसलगदा कुन्तमत्युग्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदलनिभं हारकेयूरभूषं ध्यायेत् षट्कोणसंस्थं सकलरिपुकुलप्राणसंहारचक्रं सुदर्शनमहाज्वालस्फोटिसूर्यसमप्रभः अज्ञानानन्दस्य मे देवो विष्णुर्मार्गप्रदर्शयः। यस्य स्मरणमात्रेण विद्रवन्ति सुरारयः सहस्रार्नमस्तुभ्यं विष्णुपाणितलाश्रयः। क्षिप्त्वा सुदर्शनं चक्रं ज्वालामालातिभीषणं सर्वरोगप्रशमनं कुरु देववराच्युत। सुदर्शनमहाचक्र गोविन्दस्य करायुधः तीक्ष्णोदहारमहावेग सूर्यकोटिसमप्रभ त्रैलोक्यं रक्षरक्षत्वं दुष्टदानवमर्दनं सुदर्शनमहाज्वाल छिन्दी छिन्दी महागतं छिन्दिवातं च पित्तं च छिन्दिघोरं महाविषं रोजं दाहं च शूलं च निमिषं जालगर्दभं। ये च केचिन्महोत्पाताः कार्यविघ्नकराश्चनः सुदर्शनस्य मन्त्रेण ग्रहायान्तु दिशो दशः। हरिः ॐ नमो भगवते सुदर्शनाय। भो भो सुदर्शन दुष्टं दारय दारय दुरितं हन हन पापं दह दह रोगं मर्दय मर्दय आरोग्यं कुरु कुरु। ॐ ॐ ह्रां ह्रां ह्रीं ह्रीं ह्रूं ह्रूं फट् फट् दह दह हन हन भीषय भीषय स्वाहा। ॐ मस्तकं मे सहस्रार भालं पातु सुदर्शन भ्रुवो मे चक्रराट् पातु नेत्रे द्वैर्केन्दुलोचनः कर्णो वेदस्तुतः पातु घ्राणं मे सुविभीषण महादीप्तकपोलो मे ओष्ठो रुद्रवरप्रदः दन्तान् पातु जगद्वन्द्यो रसनां मम सर्वदा सर्वविद्यार्णवः पातु गिरं वागीश्वरो मम वीरसिंहो मुखं पातु चिबुकं भक्तवत्सल सर्वदा पातु कण्ठं मे मेघगम्भीरनिस्वनः मम स्कन्दयुगं पातु धराभारापहारक बाणासुरभुजारण्यधावाग्नि पातु मे भुजौ कालनेमिशिरश्चेता पातु मे कूर्परद्वयं करो दिव्यायुधः पातु नखान् वज्रनखोपमः कुक्षो पातु महाशूरः स्तनौ शत्रुनिषूदनः पातु मे हृदयं भक्तजनानन्दश्च सर्वदा सर्वशास्त्रार्थसद्भूति हेतो पातु उदरं मम वक्षः पातु महाधारो दिवि दानवमर्दनः पार्श्वौ मे पातु दीनार्तशरणागतवत्सलः सर्वदा पृष्ठदेशं मे देवानामभयप्रदः नाभिं चट्कोणधामा मे पातु घण्टारवक्कटिम् आदिमूलपुमान् पातु गुह्यदेशं निरन्तरम् ऊरो पातु महाशूरो जानुनी भीमविक्रमः जङ्गे पातु महावेगो गुल्फौ पातु महाबलः पादौ पातु सदा श्रीदो ब्रह्माधीरविवन्दितः पादौ पादतलद्वन्द्वं विश्वभारो निरन्तरं सुदर्शननृसिंहो मे शरीरं पातु सर्वदा
मम सर्वाङ्गरोमाणि ज्वालाकेशस्य रक्षतु मम सर्वाङ्गकान्तिं वे कल्पान्ताग्निसमप्रभः अन्तर्बहिश्च मे पातु विश्वात्मा विश्वतोमुखः रक्षाहीनञ्च यत्स्थानं प्रचण्डस्तत्र रक्षतु सर्वतो दिक्षु मे पातु ज्वाला शतपरिवृतः त्रिणय मे पातु मे प्राणान् भ्रातॄन् पात्वनलद्युतिः भार्यां लक्ष्मीसखः पातु पुत्रान् पातु सुदर्शनः श्रीकरो मे श्रियः पातु बन्धून् पातु बलादिकः गोपांश्चैव पशून् पातु सहस्रारधरः सदा क्षेत्रं विश्वम्भरः पातु मित्रं पात्वघनाशनः दिवारात्रो च मां पातु अहिर्भुज्ञवरप्रदः षोडशोत्तुङ्गबाहुस्तु पातु मे राज्यसम्मुखम् वैरिविद्वेषसङ्घेतु सङ्ग्रामे शत्रुसूदनः अवान्तर अवादाश्च त्रासयेत् सार्वकालिकम् आदिव्याधिमहाव्याधिमध्ये चोपद्रवे ततः अपमृत्यो महामृत्यो नाशयेत् चक्रनायकः परप्रयुक्तमन्त्राञ्च यन्त्रतन्त्रविभञ्जनः सुदर्शनो अयमस्माकं दुर्दशा दुःखनाशनः सर्वसम्पत्प्रदाता मां चक्रराजो निरन्तरम् जपं पातु जगद्वन्द्यो मनसामक्षयप्रदः प्रमादाञ्चास्त्रधामासौ ज्ञानं रक्षतु सर्वदा अणिमादिर्महेश्वर्यं पातु साम्राज्यसिद्धिदः तिर्यग्ज्वालाग्निरूपश्च नष्टराज्यार्थतो मम राज्यं पातु सहस्रार पादार्थिं पातु चाच्युतः चतुरङ्गबलस्तोमं रक्षत्वं चक्रभावनः ज्योतिर्मयश्च चक्रराज सर्वान् वरुणरक्षकः अखण्डमण्डितः पातु परचक्रापहारकः त्रिविक्रमश्चक्रराजः पातु धैर्यं सदा मम नवोदशदिशि व्याप्ति कीर्तिं पातु सुदर्शनः आयुर्बलं धृतिं पातु लोकत्रयभयापः सुधामण्डलसंविष्टा माया पञ्चशीतलः राजद्वारे सभामध्ये पातु मां चण्डविक्रमः पूर्वे सुदर्शनः पातु आग्नेये पातु चक्रराट् याम्ये रथाङ्गकः पातु त्रिणेमि पातु नैऋते लोकत्रयप्रभाकारज्वालो रक्षतु पश्चिमे षट्कोणः पातु वायव्ये यस्तराजोत्तरां दिशम् ईशान्यां चक्रराट् पातु मध्ये भूचक्रचक्रिणः अनन्तादित्यसङ्काशक्ष्मान्तरिक्षो च पातु मे सर्वतो दिक्षु मे पातु ज्वालासाहस्रसंवृतः एवं सर्वत्र संरक्षं सर्वदा सर्वरूपवान् सकारः प्रतिविज्ञेयो हकार अपोच्यते स्राकारो वायुरुक्तश्च रकारोऽम्बर उच्यते हुङ्कारमग्निरित्याहुः फट्कारं सूर्यरूपकम् स्वाहाकारं यशन्मूर्ध्नि पीतरक्तसुवर्णकम् सकारं नासिकायां तु हकारं वदने न्यसेत् स्राकारं हृदये चैव सृष्टिसंहारकारणं रकारं विन्यसयेद्भुज्य घुङ्कारं जानुद्वेषके पकारं गुल्फदेशे तु टकारं पादयोर्न्यसेत् सर्वाणि चैव वर्णानि जप्यान्यङ्गुलिपर्वशो क्षिप्रं सौदर्शनं चक्रं ज्वालामालादिभीषणं सर्वदैत्यप्रशमनं कुरु देववराच्युतः सुदर्शनं महाज्वाल छिन्दि छिन्दि सुवेदनां परयन्त्रं च तन्त्रं च छिन्दि मन्त्रोषधादिकं सुदर्शनं महाचक्र गोविन्दश्च करायुधः सूक्ष्माधार महावेग छिन्दि छिन्दि सुभैरवम् छिन्दिपातं च लोतं च छिन्दि घोरं महद्विषम् इति सौदर्शनं दिव्यं कवचं सर्वकामदं सर्वबाधाप्रशमनं सर्वव्याधिविनाशनं सर्वशत्रुक्षयकरं सर्वमङ्गलदायकं त्रिसन्ध्यं पठतां नृणां सर्वदा विजयप्रदां सर्वपापप्रशमनं भोगमोक्षैकसाधनं प्रातरुत्थाय यो भक्त्या पठेदेतत् सदा नरः
तस्य सर्वेषु कालेषु विघ्नं क्वापि न जायते। यक्षराक्षसवैतालभैरवाश्च विनायका शाकनी डाकनी ज्येष्ठा निद्रा बालग्रहादयः भूतप्रेतपिशाचाद्या अन्ये दुष्टग्रहा अपि कवचश्चास्य जप्तारं दृष्टमात्रेण ते किला पलायन्ते यथा नागा पक्षिराज्यस्य दर्शनात् अस्यायुधं पुरश्चर्यं दशांशं तिलतर्पणं हवनं तर्पणं चैव मार्जनं गन्धवारिणा पुष्पाञ्जलिर्दशांशं च मिष्टान्नं सघृतप्लुतं चतुर्विंशद्विजा भोज्या वैष्णवा वेदपारगाः पञ्चसंस्कारसम्पन्नास्ततः कार्याणि साधयेत् विन्यस्याङ्गे स्विदं धीरो युद्धार्थं यो विगच्छति रणे जित्वाखिलान् शत्रुं विजयी भवति ध्रुवाम् मन्त्रिताम्बुत्रिवारं वा पिबेत् सप्तदिनावधि व्याधयः प्रविनश्यन्ति सकलः कुक्षिसम्भवा मुखप्रक्षालने नेत्रनासिका रोगनाशनं भीतानामभिषेकं च महाभयनिवारणं सप्ताभिमन्त्रितानेन तुलसी मूलमृत्तिका लेपान्नश्यन्ति ते रोगाः सद्य कुष्ठादयो किलः ललाटे तिलकं स्त्रीणां मोहनं सर्ववश्यकृत परेषां मन्त्रयन्त्राणि तन्त्राण्यपि विनाशकृत व्यालसर्पादि सर्वेषां विशापहरणं परं सौवर्णे रजते वापि भूर्जे ताम्रादिकेऽपि वा लिखित्वा त्वर्चयेद्भक्त्या स श्रीमान् भवति ध्रुवम् बहुना किमिहोक्तेन यद्यद्वाञ्छति यो नरः सकलं प्राप्नुयादस्य कवचस्य प्रसादतः सकलं प्राप्नुयादस्य कवचस्य प्रसादतः ध्वजे गजानामतवाजिसायके शरैष्ममोगेष्वतवीरपट्टके लिखे च चक्रं विजयेषु संयुगे स्वमोघवीर्यां जयमाप्नुयाद्ध्रुवम् श्रीः प्रवृत्ते परिपूजनीयो यभीष्टसिद्धिं कुरुते सुदर्शनः कन्याञ्च भर्ता पुरुषो वधूं च लभेत् च विद्यां धनधान्ययुक्तां लभेत् च विद्यां धनधान्ययुक्तां लभेत् च विद्यां धनधान्ययुक्ताम् इति श्रीसुदर्शनकवचम्।